कल्याणवृष्टिभिरिवामृतपूरिताभिः लक्ष्मीस्वयंवरणमङ्गलदीपिकाभिः सेवाभिरम्ब तव पादसरोजमूले नाकारि किं मनसि भाग्यवताञ्जनानाम्। एतावदेव जननि स्पृहणीयमास्ते त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे सान्निध्यमुद्यदरुणायुतसोदरस्य त्वद्विग्रहस्य परया सुधया प्लुतस्य। ईशत्वनामकलुषाः कति वा न सन्ति ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः एकः स एव जननि स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत्प्रणतिं करोति। लब्ध्वा सकृत् त्रिपुरसुन्दरि तावकीनं कारुण्यकन्दलितकान्तिभरं कटाक्षं कन्दर्पकोटिसुभगास्त्वयि भक्तिभाज सम्मोहयन्ति तरुणिर्भुवनत्रयेऽपि। ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे त्वत्संस्मृतो यमभटाभिभवं विहाय दीव्यन्ति नन्दनवने सह लोकपालैः। हन्तुः पुरामधिगलं परिपीयमानः क्रूरः कथं न भविता गरलस्य वेगः नाश्वासनाय यदि मातरिदं तवार्थं देहस्य शश्वदमृताप्लुतशीतलस्य। सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवि त्वदङ्घ्रिसरसीरुहयोः प्रणामः। किं च स्फुरन्मकुटमुज्ज्वलमातपत्रं द्वे चामरे च महतीं वसुधां ददाति। कल्पद्रुमैरभिमतप्रतिपादनेषु कारुण्यवारिधिविरम्ब भवत्कटाक्षैः आलोकयत्त्रिपुरसुन्दरि मामनाथं तव्येव भक्तिभरितं त्वयि बद्धतृष्णं। हन्तेतरेष्वसि पुदांसि निधाय चाने भक्तिं वहन्ति किल पामरदैवतेषु। त्वामेव देवि मनसा नमनुस्मरामि त्वामेव नौमि शरणं जननि त्वमेव। लक्ष्मीषु सत्स्वपि कटाक्षनिरीक्षणानाम् आलोकयत्त्रिपुरसुन्दरि मां कदाचित्। नूनं मया तु सदृशः करुणैकपात्रं जातो जनिष्यति जनो न च जायते वा।